यत्रत्रातुमिदं जगज्जलजिनी बन्धौ समभ्युद्गते ध्वान्तध्वंसविधौ विधौ तविनमन्निःशेषदोषोच्चये वर्तन्ते क्रतवः शतक्रतुमुखा दिव्यन्ति देवादिवि द्राङ्नः शुक्तिमुचं व्यनक्तु सगिरं गिरवानवन्द्यो रविः। परमादरणीय अध्यक्ष महोदया, समुपस्थिता विद्वांसा, प्रतिभागिन रूपेण समुपस्थिता छात्र छात्राश्च, वर्तमाने अंग्रेजी दिनांक 3/8/2020 ईस्वीतः 9/8/2020 ईस्वी यावत् परंपरानुसारेण संस्कृत सप्ताहस्य आयोजनं समारोहं प्रचलति। अस्मिन् संस्कृत सप्ताहावसरे प्रथमे दिने डॉक्टर उदय कुमार झा, प्रधानाचार्य कीर्तिनारायण कामाख्या संस्कृत महाविद्यालय महरैल मधुबनी द्वारा मंगलाचरण मकुर्बाणः प्रथमं वाग्देवीं प्रपूज्य दीपं प्रज्वाल्य संस्कृत सप्ताहस्य ऑनलाइन उद्घाटनं कृतवान् अस्ति। श्रीमन्तः प्रधानाचार्य द्वारा निर्देशित चयनित विषयः वर्तते ज्योतिषस्य आरोग्ये भूमिका इति निर्धारित विषयमवलम्ब्य स्वल्पधिया अहं किञ्चित् विवक्ष्यामि। विदितमेवास्ति यत् प्राचीनकालादेव खड्गेषु वेदेषु ज्योतिषशास्त्रस्य महत्वपूर्णं स्थानं वर्तते। यथा ज्योतिषशास्त्रस्य मूर्धन्य विद्वान् श्रीमता भास्कराचार्येणापि स्वरचित सिद्धांत शिरोमणि नामक ग्रंथे मध्यमाधिकारे ज्योतिषशास्त्रस्य वेदांगत्वं निरूप्य वेदांगत्वात् अवश्यमेव अध्येतव्यं सकल अधिकारिणो जनैः। यथा वेदास्तावात् यज्ञ कर्म प्रवृत्ता यज्ञाः प्रोक्तास्ते तु कालाश्रयेण शास्त्रा तस्मात् कालबोधो जत स्यात् वेदांगत्वं ज्योतिषस्योक्तमस्मात्। शब्दशास्त्रं मुखं ज्योतिषं चक्षुषी श्रोत्रमुक्तं निरुक्तं च कल्पः करौ जातु शिक्षास्य वेदस्य सा नासिका पादपद्मद्वयं छन्द आद्यैर्बुधैः। वेदचक्षुः किलेदं स्मृतं ज्योतिषं मुख्यता चाङ्गमध्येस्य तेनोच्यते संयुतो पीतरैः कर्णनासादभिश्चक्षुखाङ्गेन हीनो न किञ्चित् करः। तस्माद्विजेरध्ययनीयमेतत् पुण्यं रहस्यं परमं च तत्त्वं जो ज्योतिषं वेत्ति नरः स सम्यक् धर्मार्थकामान् लभते यशश्च। अयं ज्योतिषशास्त्रः ग्रहनक्षत्रादि पदार्थान् स्वरूपं स्थितिं
ज्ञानस्य शास्त्रमस्ति तथा विश्वस्य शुभाशुभ फलानां दिग्दर्शनं प्रकटीकरणं शास्त्रं ज्योतिषशास्त्रं वर्तते कथ्यते वा। इदमेवास्य ज्योतिषशास्त्रस्य प्रयोजनम् अस्ति यथा नारद प्राह प्रयोजनं तु जगतः शुभाशुभ निरूपणम्। अयं शास्त्रः अयं ज्योतिषशास्त्रः पूर्वजन्मार्जितं कृतं कर्मम् अस्मिन् जन्मनि प्रकटीकरोति यथा वराहमिहिरेण स्वरचित लघुजातिके नामाविधं पुस्तके कथितवान् यत् यदुपचितमन्य जन्मनि शुभाशुभं तस्य कर्मणः पंक्तिं व्यञ्जयति शास्त्रमे तत्तमसि द्रव्याणि दीप इव। अपि च ग्रहबद्धं कर्मफलं शुभाशुभं सर्वजन्तूनाम् अनयैव दिशा प्राणिनां पूर्वजन्मार्जितं शुभाशुभं कृतं कर्मं यह जन्मनि ग्रहरूपेण परिवर्तितं भूत्वा कर्मजन्यफलं ददाति। अन्यै कथितं यत् ग्रहाः देवानां शक्तिः अंशरूपमस्ति यथा सिद्धांत शिरोमणिकार सिद्धांत तत्व विवेककार श्रीमता कमलाकरेण स्वरचित सिद्धांत तत्व विवेके कथितवान् अस्ति जप पूजन हेतोस्ते निर्मिता देवतांशका सदेव शक्ति स्वरूप ग्रह प्राणिनां दशा परिपाक काले अर्थात दशांतर दशा काले समये अशुभत्वात् कष्टं शुभत्वात् आरोग्यं फलं ददाति। यदा आरोग्यं फलं ददाति तदा भाग्यवृद्धिः नरस्य भाग्यवृद्धिः शुभत्वं जायते। यदा अशुभं फलं ददाति तदा रुग्णं भवति। तस्मिन् परिपाक काले अर्थात दशांतर दशा काले समये तत्तद् ग्रहस्य शांति जापम अनुष्ठानं पूजाम् अभिधाय शांति क्रियते। तदा दुष्ट फलस्य निवृत्तिः भवति यथा ग्रहाणां फलं स्वदशासु फलदा सर्वे। पुनः श्रीमता वराहेण रचितः लघुजातिके कालपुरुषस्य कालपुरुषाणां अंगविभागः कृतः। कालनरस्यावयवान् पुरुषाणां चिन्तयेत् प्रसवकाले सद्ग्रह संयोगात् पुष्टाः सोपद्रवास्ते च। शीर्ष मुख बाहु हृदयोदरानि कटिबस्ति गुस्ज संज्ञानि
ऊर्जानुजंघे चरणाविति राशयो जाद्या, अर्थात अजाद्या मेघादि मीनांत जावत द्वादश राशयः रास द्वादश राशयः कालनरस्य शीर्षं मुखं बाहु हृदयम् उदरः कटिः बस्ति गुज्ज स्थानम् उरु जंघा चरण इति क्रमेण अंग विभागेन कृता। जस्मिन् विभागे ग्रहा पुष्टा सन्ति तदंगम पुष्टम जायते। जस्मिन् विभागे ग्रह क्षुद्रा अर्थात पापिनो ग्रहा तिष्ठन्ति तदंग विभागे अंगम दुष्टम अर्थात रुग्णम जायते। अथानन्तरं सूर्यादि नवग्रहा शुभाशुभम भूत्वा प्राणिनां दशांतर्दशा समये कष्टम आरोग्यम च ददाति। आरोग्ये ग्रहाणां निम्नांकिता भूमिका वर्तन्ते, यथा सूर्य शारीरिक दृष्ट्या कालपुरुषस्य सूर्यः आत्मा वर्तते। यदि सूर्यः बली स्यात् तदा जातकस्य आत्मा हृदयः रक्त संचालन अक्ष कुक्ष मेरुदंड कर्ण स्नायु आदि लग्नात् त्रिखडदश एकादश स्थाने स्थिते सूर्ये शुभम फलम ददाति। सप्त अष्ट द्वादश भावे अशुभम फलम ददाति। तदा अवयवानां प्रतिनिधिं करोति। यदि सूर्यः शुभः स्यात् तदा एतेषाम् अंगानां पुष्टं करोति। यदि अशुभः स्थिते स्यात् तदा वर्णितांगानि दुःखं ददाति। तदा सूर्यस्य जपादिकम् अनुष्ठानादिकं रत्न धारणं च कर्तव्यम् इति कारणेन कालनरस्य अंगम शुभम अर्थात स्वस्थम जायते आरोग्यम जायते इति सूर्यस्य। तदनन्तरं चंद्रः वर्तते। चंद्रः कालपुरुषस्य चेतः अर्थात चेतना वर्तते। चंद्रः चंद्रग्रह लग्न पंचम षष्ठ सप्त अष्ट नव द्वादश भावे बालारिष्टम करोति।
अशुभस्थित अयं चंद्रः अशुभस्थिते पाण्डुरोगम् अजीर्णः शीतज्वरः गठियाबात जलाघात पीनस रोगम मूत्र कृच्छ जन्य रोगम मानसिक रोगम मस्तिष्क रोगम एतेषाम् अंगानि मुपरि चंद्रस्य प्रभावः जायते। शुभस्थिते आरोग्यं करोति अशुभस्थिते चंद्रस्य शान्त्यर्थं जपादिकं रत्नधारणं च कुर्यात्। तदनन्तरं कुजग्रह वर्तते। कुजग्रह कालपुरुषस्य सत्वम् अर्थात बलं भवति। कुजः लग्नतः त्रिखट 10 एकादश भावे शुभम लग्न चतुर्थ पंचम सप्त अष्ट नव द्वादश भावेषु अशुभम फलम ददाति। अयं कुजः अर्थात मंगलः अशुभस्थिति प्राप्नोति तदा रक्तदोषम दुर्घटना जन्य कष्टम कंठरोगम गलारोगम गठिया ज्वरताप अग्निकांडम सिरदर्दम मुकदमा रक्तदोषम जनयते। शुभस्थिते शुभम फलम ददाति आरोग्यम लभते अशुभस्थिते दुःखम ददाति तदा जपादिकं रत्नधारणं च कुर्यात् तदा आरोग्यम प्राप्यते लभते। तदनन्तरं बुध ग्रह वर्तते। बुधस्य स्थानम् अस्ति। बुधः कालनरस्य वाणी अस्ति। अयं बुधः लग्नतः द्वि-अष्टभावे अशुभम फलम ददाति अन्यत्र शुभम फलम करोति। अशुभस्थिते बुधः हृदय रोगम टीबी रोगम लीवरजन्य कष्टम प्लीहारोगम नासिका कर्णरोगकरः पित्तरोगः चर्मरोगश्च उच्चस्थानात् पतनम कफजन्य खांसी आदि रोगोत्पन्नं करोति। अस्मिन् एवावसरे अर्थात दशांतर दशा समये जपः अनुष्ठानादिकं कार्यं रत्नादि धारण कृतेन आरोग्यं लभते। एतदनन्तरं गुरुः वर्तते। गुरुग्रह कालपुरुषस्य ज्ञानं वर्तते। गुरुः लग्नात् अष्टद्वादश स्थाने स्थितित्वेन अरिष्टं प्रजनयते। शेखस्थानोपरित्वेन
अरिष्ट निवारणम शुभ फलम च ददाति। अशुभस्थिते गुरुः दक्षिण कर्णः गैस्ट्रिक ज्वर पांडुरोग यकृत रोग राजरोग देवबाधा मतिभ्रमम च करोति। तस्मिन् समये अर्थात जस्मिन् समये गुरु अशुभम फलम ददाति तदा गुरोर्जपः कर्णेन रत्नधारणेन आरोग्यम प्राप्यते। एतदनन्तरं शुक्रः वर्तते। शुक्रः कालपुरुषस्य मुखं कालपुरुषस्य सुखं वर्तते। शुक्रः लग्नतः अष्ट द्वादश स्थाने अशुभः भवति। अन्य स्थाने अर्थात एतदरिक्त स्थाने स्थिते सति शुभम फलम प्रददाति। अशुभ स्थिते कोढ़ वात पित्त तथा कफजन्य रोगम नेत्र पीड़ाओं मूत्र पीड़ा धातु रोगम प्रमेह रोगम सुजाक रोगम गठिया टीबी भूत बाधाओं मति भ्रमादि जन्य उपद्रवम करोति। अशुभ स्थिति शुक्रस्य दशांतर्दशा समय प्राप्ते सति समयं प्राप्ते सति शुक्रस्य मंत्रस्य जपः रत्नधारणं शांति प्राप्यते। तदनन्तरं आरोग्यं लभते। एतदनन्तरं शनिग्रह वर्तते। शनिग्रह कालनरस्य दुःखम् अस्ति। अयं शनि द्विसप्त अष्ट द्वादश स्थाने स्थितित्वेन अरिष्टं करोति। मार्केशं च मार्केशग्रह संबंधकृतेन स्वयमपि मार्केशं भवति। प्रबल मार्केशं भवति तदा शारीरिक कष्टं प्रजनयते। अशुभ स्थिते शनि अस्थिरोग दंत रोग बृहत आंत तथा मांसपेशीजन्य प्रभावम् उत्पादयते। अतः एतत् प्रशमनार्थं शनैर्जपः रत्नधारणं कृतेन आरोग्यं भवति। तदनन्तरं राहुः ग्रहः वर्तते। राहुग्रह अयं लग्नतः त्रिखट् दश भावेषु कारको भवति। अन्यत्र स्थाने स्थितित्वेन शुभ संबंधे शुभम अशुभ ग्रह संबंधेन अशुभम फलम ददाति। अयं राहु अस्थि संधि दंत कुक्षि चरण भागस्य कारको भवति। अशुभ स्थिते राहोर्जपः रत्नधारणं च कुर्यात्।
तदा आरोग्यम प्रजायते। एतदनन्तरं केतुग्रहः वर्तते। अयं केतुग्रहः लग्नस्थानात् द्विअष्ट भावयो भावयो कारकः वर्तते। शारीरिक दृष्ट्या अयं केतुः उरु हृदयस्य प्रतिनिधिं करोति, तथा हृदयरोगैः हृदयरोगः नशीली पदार्थस्य प्रतिनिधित्वं करोति। अशुभस्थिते केतुर्जपः रत्नधारणं च कर्तव्यम्, तदा आरोग्यं प्राप्यते। आयुर्वेद शास्त्रेपि ज्योतिष शास्त्रस्य महत्वपूर्णं योगदानं वर्तते। ज्योतिष ज्ञानमन्तरा औषधीनां निर्माणं यथासमयं न सम्पद्यते। कारणं स्पष्टमस्ति यत् ग्रहाणां तत्त्व स्वभावं ज्ञात्वा तदनुसारं तत्तत्त्वं स्वभावयुक्त औषधीनां निर्माणकरणेन औषधयः विशेषरूपेण लाभकरः भवति। अर्थात् यः भिक्खुः अस्य ज्योतिषशास्त्रस्य ज्ञानस्य अनभिज्ञाः ते अभूतपूर्व लाभप्रद औषधयस्य निर्माणं न कर्तुं शक्यते। अतएव आरोग्ये ज्योतिषशास्त्रस्य अहं भूमिका वर्तते। ज्योतिषशास्त्रे अरिष्टग्रह शमनार्थं रत्नधारणम् अपि सकलं चिकित्सा वर्तते। रत्नधारणम् अपि सफलं चिकित्सा वर्तते। यथा ग्रहाणां रत्न निम्नांकितं वर्तते, यथा माणिक्य मुक्ताफल विद्रुमाणि गारुत्मकं पुष्पक वज्रनीलम गोमेद वैदूर्जक मरकतः स्युः रत्नान्यथो ज्ञस्य मुदे सुवर्णम। अर्थात सूर्यस्य रत्नम माणिक्यम वर्तते, चंद्रस्य मुक्ताफलम अर्थात मोती वर्तते, कुजस्य विद्रुमः अर्थात मूंगा वर्तते, बुधस्य रत्नः गारुत्मकः अर्थात पन्ना इति वर्तते। गुरोः रत्नम पुष्पकम वर्तते, पुष्पकम अर्थात पोखराजः वर्तते। शुक्रस्य रत्नम वज्रः अर्थात हीरा वर्तते। शनिर्ग्रहस्य नीलम शनिर्ग्रहस्य रत्नम नीलमः वर्तते। राहोः ग्रहस्य गोमेदं वर्तते, गोमेदः वर्तते। केतुग्रहस्य रत्नम वैदुर्जकम अर्थात वैदुर्जक नामक मणिविशेष वर्तते। तथा ज्ञस्य मुदे सुवर्णमपि धार्जम् इति कथितवान् अस्ति। अर्थात बुधस्य प्रीत्यर्थम अर्थात बुधस्य अनिष्ट जन फल नाशार्थम नरस्य सुवर्णम
नगम धार्जम धारणीयम तदा बुधग्रहस्य शमनम अर्थात शांतिर्जायते। एतदरिक्तम किडनी संबंधी रोगे किडनी संबंधी रोगे दाने फिरंग अर्थात किडनी स्टोन धारणम करणेन किडनी संबंधित बाधाजन्य रोग मुक्तो भवति। एतदरिक्तम पाइल्स रोगे माहे मारियम नामाविधम उपरत्नम धार्जम माहे मारियम रत्न धारणेन पाइल्स संबंधी रोगस्य निवृत्ति जायते। ब्लड प्रेशर रोगे अधुना ब्लड प्रेशर रोगः बहुधा भवन्ति। अस्य निवारणार्थं मकनातीस अर्थात लोड स्टोन नामाविधम उपरत्न धारणेन लाभप्रदो भवति। अर्थात लोड स्टोन उपरत्न धारण कृतेन ब्लड प्रेशर रोगस्य विमुक्ति जायते। हर्ट रोगे होलदिली प्रस्तर धारणेन हर्ट दृढ़ो जायते अर्थात हर्ट मजबूतम भवति। तेन होलदिली रत्न धारण कृते सति हर्ट रोगिणस्य हर्टः मजबूतम भविष्यति। एतदरिक्तम सर्पदंशन प्रसंगे यदि कश्चित् जनः सर्पदंशनेन पीडितो जातः तदा जहरमुहरा इति धारणेन सर्पदंशजन्य विष स्खलितो भविष्यति आरोग्यं च लभते। इति अनेकानि उपरत्नानि सन्ति जे अशुभग्रहाणां शमनार्थं रत्नधारणं कृतेन अरिष्टं नाशं प्राप्नोति। नरः नैरुज्यं प्राप्यते रोगस्य मुक्ति जायते आरोग्यं च लभते। अंततः अर्थात निष्कर्षतया इदं कथितुं शक्यते यत् अयं ज्योतिषशास्त्रः आरोग्यलाभार्थं महत्वपूर्ण योगदानं
भूमिकां निर्वहनं करोति निश्चयः। अतएव समाजे ज्योतिषस्य महत्त्वं स्थानं वरीवर्ति। ज्योतिषस्य आवश्यकता समाजे पदे पदे अस्ति। यथा जन्मतः मृत्युपर्यन्तं ये चत्वारिंशत् संस्काराः सन्ति ते सर्वे ज्योतिषशास्त्रे एव निबद्धाः सन्ति। एतस्मात् कारणात् ज्योतिषशास्त्रस्य अध्ययनं परमावश्यकम् अस्ति। अयं ज्योतिषशास्त्रः दृष्टान्तरूपेण समग्रे समुपस्थिताः सन्ति। यथा अस्य शास्त्रस्य विश्वसनीयता ग्रहणपरिलेखे भवति। कथितवान् अस्ति अयं ज्योतिषशास्त्रस्य साक्षिणः सूर्यचंद्र ग्रहणं स्यात्। चंद्रार्कौ यत्र साक्षिणो प्रत्यक्षं ज्योतिकं शास्त्रं चंद्रार्कं यस्य साक्षिणो। अन्य शास्त्रे पदे पदे अविश्वसनीयता सन्ति, किन्तु अस्मिन् ज्योतिषशास्त्रे न कश्चित् विवादः। ज्योतिषशास्त्रः प्रत्यक्षशास्त्रः वर्तते। एतस्मात् कारणात् ज्योतिषशास्त्रस्य अध्ययनं कर्तव्यम्। आवश्यकता वर्तते अस्य ज्योतिषशास्त्रस्य उपादानं महत्त्वं समाजे प्रचार प्रसारस्य इति कथित्वा अहं विरमामि। जयतु संस्कृतम्।